दशगं मून भक्तिप्रार्थना पठन्तो नामानि प्रमदभरसिन्धौ निपतिता स्मरन्दो ते वरद कथयन्दो गुणकथा भक्तास्त्वयि खलु रमन्दे परममुनहं धन्यान् मन्ये गद गदृष्टं कष्टं तव चरणसेवा रसभरेऽप्यनासक्तं चित्तं भवति बदविष्णो कुरुदयां भवत्पादा नामनिवहानहं नाम निवहानहं गायं गायं कुहचन विवत्स्यामि विजने कृपाते जाता चेत् किमिव न हि लभ्यं तनुभृतां मदीयक्लेशौघप्रशमनदशा नाम कियदी न ना के के लोकेऽस्मिन्ननिशमयि शोकाभिरहिता भवद्भक्ता मुक्ता सुखगदिमसत्ता विदधदे मुनिप्रौढारूढा जगति खलु गूढात्मगदयो भवत्पादाम्भोजस्मरणविरुजो नारदमुखात् चरन्तीश स्वैरं सततपरिनिर्भातपरचित् सदानन्दाद्वैतप्रसरपरिमग्ना भवद्भक्तिस्विता भवतु मम सैव प्रशमयेदशेषक्लेशौघं न खलु हृदि सन्देहकणिका न चेद्वासस्योक्तिस्तव च वचनं नैगमवजो भवेन्मिथ्या प्रायमखिलम् भवद्भक्तिस्तावत् प्रमुखमधुरात्वद्गुणरसात् किमप्यारूढ चेदखिलपरिताभप्रशमनी पुनश्चान्दे स्वान्दे विमलपरिमोधोदयमिळ किमद् प्रार्थ्यमपरम् विधूय क्लेशान् मे कुरुचरणयुग्मं धृदरसन् भवत्क्षेत्रप्राप्तौ करमपि च पूजन ते पूजनविधौ भवन्मूर्त्यालोके नयन मध ते पादतुलसी परिघ्राणे घ्राणं श्रवणमपि ते चारुचरिते प्रबोदाधिव्याधिप्रसभचलिते मामदहृदि त्वदीयं तद्रूपं परमरसचिद्रूपमुदयात् उदञ्जद्रोमाञ्जो गलितबहु हर्षाशुनिवहो दुर्बशमपीडा भवान् मरुद्गेहाधीशदै खलु पराञ्जोऽपि सुखिनो भवत् स्नेहि सोऽहं सुबहु परिदप्ये च किमिदम् अकीर्तिस्ते मा भू गदभारं प्रशमयन् भवद्भक्तो तं सं झटिदि कुरु मा कंसदमना किमुक्तैर्भूयोऽभिस्तव हि करुणा यावदुदियादहं तावदेव प्रहितविविधार्थप्रलपिता पुर लप्ते पादे वरद तव नेष्यामि दिवसान् यथा शक्तिव्यक्तं न दिनुदिनि सेवा विरचयन्